ఓం నమ శివాయ. ఏవమరాజ్య గౌరీశం దేవం మృత్యుంజయేశ్వరం మృత సంజీవనం నామ్నా కవచం ప్రజపేత్ సదా. సారత్సరతరం పుణ్యం గుహ్యాద్గుహ్యతరం శుభం మహాదేవస్య కవచం మృత సంజీవనామకం. समाहिता मना भूत्वा शृणुष्व कवचं शुभं श्रुत्वैदधिव्यकवचं रहस्यं कुरु सर्वदा. वराभयकरो यज्वा सर्वदेवानिषेवितः मृत्युञ्जयो महादेवः प्राच्यं मां पातु सर्वदा. दधानः शक्तिमभयं त्रिमुखं षड्भुजः प्रभुः सदाशिवोऽग्निरूपी ममाग्नेयं पातु सर्वदा. अष्टादशभुजोपेतो दण्डाभयकरो विभुः यमरूपी महादेवो दक्षिणास्यां सदावतु. खड्गाभयकरो धीरो रक्षो गणनिषेवितः रक्षोरूपी महेशो मां नैऋत्यं सर्वदावतु. पाशाभयभुजः सर्वा रत्नाकरनिषेवितः वरुणात्मा महादेवः पश्चिमे मां सदावतु. गदाभयकरः प्राणनायकः सर्वदा गतिः वायव्यां मारुतात्मा मां शङ्करः पातु सर्वदा. शङ्काभयकरो स्तोमां नायकः परमेश्वरः सर्वात्मां तरदिग्भागे पातु मां शङ्करः प्रभुः. शूलाभयकरः सर्वा विद्यानामाधिनायकः ईशानात्मा तथैशान्यां पातु मां परमेश्वरः. ऊर्ध्वभागे ब्रह्मरूपी विश्वात्माधः सदावतु. शिरो मे शङ्करः पातु ललाटं चन्द्रशेखरः. भ्रूमध्यं सर्वलोकेशस्त्रिनेत्रो लोचनेवतु. भ्रूयुग्मं गिरीशः पातु कर्णौ पातु महेश्वरः. नासिकां मे महादेव ओष्ठौ पातु वृषध्वजः. जिह्वं मे दक्षिणामूर्तिद्धं तान्मे गिरीशोऽवतु. मृत्युञ्जयो मुखं पातु कण्ठं मे नागभूषणः. पिनाकी मत्करौ पातु त्रिशूली हृदयं मम. पञ्चवक्त्रौ स्तनौ पातु उदरं जगदीश्वरः. नाभिं पातो विरूपाक्षः पार्श्वौ मे पार्वतीपतिः. कटद्वयं गिरीशो मे पृष्ठं मे प्रेमदाधिपः. गुह्यं महेश्वरः पातु ममोरु पातु भैरवः. जानुनी मे जगद्धर्ता जङ्गे मे जगदम्बिका. पादौ मे सततं पातु लोकवन्द्यः सदाशिवः. गिरीशः पातु मे भार्यं भवः पातु सुतान् मम. मृत्युञ्जयो ममायुष्यं चित्तं मे गणनायकः. सर्वाङ्गं मे सदा पातु कालकालः सदाशिवः. एतत्ते कवचं पुण्यं देवतानां च दुर्लभं
मृतसञ्जीवनं नाम्ना महादेवेन कीर्तितं सहस्रावर्तनं चास्य पुरश्चरणमीरितं यः पठेत् शृणुयात् नित्यं श्रावयेत् सुसमाहितः सकालमृत्युं निर्जित्य सदायुष्यं समाश्नुते हस्तेन वा यदा स्पृष्ट्वा मृतं सञ्जीवयत्यसौ अतयो व्याधयस्तस्य न भवन्ति कदाचन कालमृत्युमपि प्राप्तामसौ जयति सर्वदा अणिमादिगुणैश्वर्यं लभते मानवोत्तमः युद्धारम्भे पठित्वेदामष्टाविंशतिवारकं युद्धमध्ये स्थितः शत्रुः सद्यः सर्वैर्न दृश्यते न ब्रह्मदीनि शस्त्राणि क्षयं कुर्वन्ति तस्य वै विजयं लभते देव युद्धमध्येऽपि सर्वदा प्रातरुद्धाय सततं यः पठेत् कवचं शुभम् अक्षयं लभते सौख्यमिह लोके परत्र च सर्वव्याधिविनिर्मुक्तः सर्वरोगविवर्जितः अजरामरणो भूत्वा सदा षोडशवार्षिकः विचरत्यखिलान् लोकान् अर्प्य भोगांश्च दुर्लभान् तस्मादिदं महागोप्यं कवचं समुदाहृतं मृतसञ्जीवनं नाम्ना दैवतैरपि दुर्लभम् इति वसिष्ठकृतं मृतसञ्जीवनकवचस्तोत्रं सम्पूर्णम्।